तावानस्य महिमात जायास्य पूरुकः पादस्य विश्वां भूतानि त्रिपादशामृतं दिवि त्रिपादूर्धवदैत्पुरुषः पादस्य भवत् पुनः ततो विक्रमं विक्रामशासनानि शनेयभिः एतानि पादर्गाचमनीयानि समर्पयामि, पुनराचमनीयानि समर्पयामि, मानसिक पञ्चामृत स्नानं समर्पयामि, पुनः शुद्धोदक स्नानं, शुद्धयाचमनीयं जलम समर्पयामि। गणेश जी महाराज को चंदन लगाए, पुष्प चढ़ाए। भूर्भुवः स्वः गणेश देवाभ्यां नमः, पुष्पं समर्पयामि। भूर्भुवः स्वः गणेश देवाभ्यां नमः, गंधम लेपयामि। धूप और दीप का ध्यान करें। भूर्भुवः स्वः गणेश देवाभ्यां नमः, धूपम आघ्रापयामि, दीपम दर्शयामि। हाथ धो लेवे। हस्तां प्रक्षाल्य अंशतः नैवेद्यं निवेदयामि।